हरिः ओम श्री हरिगुरुभ्यो नमः। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधे वासिष्ठाय नमो नमः। बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमस्मरणात् भवेत्। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। श्री देवेन्द्रतीर्थस्वामी गुरुभ्यो नमः। श्री सुधीन्द्रतीर्थस्वामी गुरुभ्यो नमः। श्री संयमीन्द्रतीर्थस्वामी गुरुभ्यो नमो नमः। नाहं कर्ता हरिः कर्ता, नाहं कर्ता हरिः कर्ता। आयचे सुर्वेचे श्लोको। भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रमः श्रमणक्षामः सुपर्णो वायुवाहनः। भारभृत् कथितो योगी योगीशः सर्वकामदः आश्रम श्रमणक्षाम सुपर्णो वायुवाहनः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः। श्लोक पळूया। सत्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत्प्रीतिवर्धनः। नेक्स्ट श्लोकात। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। विहाय सगतिर्ज्योतिः सुरुचिर्हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः। विहाय स गतिः ज्योतिः, गतिर्ज्योतिः म्हणून पळय ते गतिः ज्योतिः सुरुचिर हुतभुग्विभुः म्हणून सुरुचिः हुतभुक् विभुः सुरुचिः हुतभुक् विभुः तिन्ही नाम येता सुरुचिः हुतभुक् विभुः। मागीर रविर्विरोचनः रविः विरोचनः दोन्ही नाम येयले रविः विरोचनः सूर्यः रविर्विरोचनः सूर्यः रविः विरोचनः सूर्यः तीन नाव जाले। सविता रविलोचनः सविता रविलोचनः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षिः लोकाधिष्ठानमद्भुतः। अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्विण्णः सदामर्षिः लोकाधिष्ठानमद्भुतः। नेक्स्ट श्लोको। सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः। अरौद्रः कुण्डली चक्री विक्रम्योर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः। अनन्तरूपो अनन्तश्रीः जितमन्युभयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपो अनन्तश्रीः जितमन्युर्भयापहः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः। अनन्तरूपाय नमः, अनन्ताय नमः। अनन्तरूपोऽनन्त रूपो जतरेक स्मारकस ते अकार सूचन करता तशी अनन्तरूपोऽनन्त अनन्तरूपाय नमः, अनन्ताय नमः। श्रीः श्रिये नमः। अनन्तरूपो पांच अक्षर जले संचे अनंत श्री आठ ಒಟ್ಟು 8 अक्षराचे एक पाद म्हणलेले तशी ते श्री ही म्हूण राबोका जाता। अनंतरूपो अनंत श्रीर्जित आसनवें ते श्री ही जितमन्युः जितमन्युर्भयापहः स जितमन्युः भयापहः। अनन्तरूपो अनन्तश्रीः जितमन्युः भयापहः अनन्तश्रीः तशें राबोका जाता। न्हय नातलरी ते नामाची अनंतरूपाय नमः अनंतश्रिये नमः। आनी वरलेले पायचे दिसा आमी पळोवया। आजी सांगिले सर्वय परमात्माले गुरुंगेल चरणारविंदा समर्पण करता। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयेत्। श्री हरि कृष्णार्पणमस्तु। नाहं कर्ता हरिः कर्ता, नाहं कर्ता हरिः कर्ता।